पाप से है तारती, पापियों को पाप से है तारती। সুধী ভক্তমণ্ডলী এবং মাতৃমণ্ডলী, আপনারা আসতে পারেননি, চলে আসুন। আমাদের এখনই পাঠের কাজ শুরু হয়ে যাচ্ছে, পাঠ শুরু হয়ে যাচ্ছে, ভাগবত পাঠ এখনই শুরু হচ্ছে। আপনারা যদি রাস্তাতে থাকেন তাড়াতাড়ি চলে আসুন, এখনই আমাদের পাঠ শুরু হচ্ছে। अज्ञानं तिमिरं चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। मूकं करोति वाचालं पङ्गुं गिरिं यत्कृपातमहं वन्दे श्रीगुरुं दीनतारणम्। संशतशक्ति कृष्णचैतन्यसङ्गमम् वन्दे श्रीकृष्णचैतन्यनित्यानन्द सहोदितौ गौरद्वये पुष्पवन्तौ चित्रौ छन्दौ तमनोदौ यदद्वैतं ब्रह्मोपनिषदि तदपि अस्य तनुभा य आत्मा अन्तर्यामी पुरुष इति स्वस्यं सविभवम्। षडैश्वर्यपूर्ण भगवान् सस्वयं अयं न चैतन्यात् कृष्णात् जगति परतत्त्वं परम् इह। अनारोपितचरिं चिरात् करुणायावतीर्ण कलौ समार्पयतोन्नतोज्ज्वलरसांशभुक्तिश्रियम्। हरिपुरटसुन्दरदुतिकदम्बसन्निर्मितः सदा हृदयस्कन्दरे स्फुरतु न शचीनन्दनम्। पञ्चतत्त्वात्मकं कृष्णभक्तावतरं भक्ताख्यं नमामि भक्तिशक्तिकम्। फुलेन्दिवरकान्तिम् इन्दुवदनं वराहावतंसप्रियं श्रीवत्साङ्कमुदारं कौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरिकङ्कणं सर्वाङ्गे हरिचन्दनं सुललितकुण्डलाक्रान्तगण्डुं कञ्जाक्षं कम्बुकण्ठं स्मितं सुभगं मुखं सादरेण स्तवेणुं श्यामं शान्तं त्रिभङ्गं रविकरवसनभूषितं वैजयन्ता वन्दे वृन्दावनस्थं युवती शतवृत्तं नमो ब्रह्मगोपालवेशं। जयतां शिरतु पङ्गुमम मन्दमतिर्गते मत्सर्वस्वपादाम्भुज राधा मदनमोहन। दिव्यते वृन्दारण्यकल्पद्रुमध श्रीमाद्रत्नागर सिंहासनस्ताधा शिलगोविन्ददेवै पष्टलिभ्यसेवमानं स्मरामि। श्रीमानुरसरसार्सनविनुशनैक गोपी गोपीनाथ श्रीहस्तिनम् अन्नरधितनुनं भगवान् हरिर ईश्वर जन्न विहाय गोविन्दाय प्रीतजमुनाग्रह तप्त कञ्चन गौरङ्गिनि राधे वृन्दावनेश्वरि वृषभानुसुतां देवी तं प्रणमामि हरिप्रिये। गोविन्द नन्दिनि राधे गोविन्द मनमोहिनी गोविन्द सर्वस्व सर्वकान्ता शिरोमणि। नारायणं नमस्कृतं नरं चैव नरोत्तमं। দেবীং সরস্বতীং ব্যাসং ততো জয়ং উদীরয়ে। বৃন্দাবৈ তুলসী দিব্যৈ প্রিয়াই কেশবস্য চ কৃষ্ণ ভক্তি পদে দেবী সত্যব্রতী নমো নমঃ। वञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभः एव च पतितानां पावनेभ्यो।